श्री गणेशाय नमः। अथ श्री प्रदोष स्तोत्राष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीमि पनिषद्धृतं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य शिवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्ति नन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धि धनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाच्चितिरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवा प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणु दधत्पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवासमन्तास्थिता। सेवन्ति तमनप्रदोषसमये दिवं मृडानीपतिं। गन्धर्वयक्षपतगोरग्गसिद्धसाध्या विद्याधरामपवराप्सरसां गणाश्च। येन्नि त्रिलोकनिलया सह भूतवर्गा प्राप्ति प्रदोषसमये हरपार्श्वसस्था। अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाद्या। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथा। एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः। प्रतिग्रहेरवयो निन्ये न दानाद्यैषु कर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्दोषपरिहार्थां सरलां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीमि पनिषद्धृतं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य शिवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्ति नन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धि धनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाच्चितिरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवा प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणु दधत्पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवासमन्तास्थिता। सेवन्ति तमनप्रदोषसमये दिवं मृडानीपतिं। गन्धर्वयक्षपतगोरग्गसिद्धसाध्या विद्याधरामपवराप्सरसां गणाश्च। येन्नि त्रिलोकनिलया सह भूतवर्गा प्राप्ति प्रदोषसमये हरपार्श्वसस्था। अतः प्रदोषे शिव एक एव। पूज्योत्थनान्नि हरिपद्मजाद्या तस्मिन् महेशे विधिनिज्यमाने सर्वे प्रसीदन्ति सुराधिनाथा। एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः। प्रतिग्रहैर्वयो निन्ये न दानाद्यैषु कर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्दोषपरिहार्थां सरळां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि पनिषद्धृतं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्ति नन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धि धनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाच्चितिरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ। देवा प्रदोषसमये भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणु दधत्पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवासमन्तास्थिता। सेवन्ति तमनप्रदोषसमये दिवं मृडानीपतिम्। गन्धर्वयक्षपतगोरग्गसिद्धसाध्या विद्याधरामपवराप्सरसां गणाश्च। येन्नि त्रिलोकनिलया सह भूतवर्गा प्राप्तिप्रदोषसमये हरपार्श्वसस्था। अतः प्रदोषे शिव एक एव पूज्योत्थनान्नि हरिपद्मजाद्या। तस्मिन् महेशे विधिनिज्यमाने सर्वे प्रसीदन्ति सुराधिनाथा। एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः। प्रतिग्रहैर्वयो निन्ये न दानाद्यैषु कर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्दोषपरिहार्थां सरळां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि पनिषद्धृतं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्ति नन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धि धनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाच्चितिरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ। देवा प्रदोषसमये भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणु दधत्पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवासमन्तास्थिता। सेवन्ति तमनप्रदोषसमये दिवं मृडानि पतिं। गन्धर्वयक्षपतगोरग्गसिद्धसाध्या विद्याधरामपवराप्सरसां गणाश्च येन्नि त्रिलोकनिलया सह भूतवर्गा प्राप्तिप्रदोषसमये हरपार्श्वसस्था। अतः प्रदोषे शिव एक एव पूज्योत्थनान्नि हरिपद्मजाद्या तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथा। एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः प्रतिग्रहेर्वयो निन्ये न दानाद्यैषु कर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहार्थां शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि पनिषद्धृतं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्ति नन्यमनसं गृहसरोजपूजां नित्यं प्रवृद्धि धनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाच्चितिरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवा प्रदोषसमये सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणु दधत् पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाशमन्तास्थिता सेवन्ति तमनप्रदोषसमये दिवं मृडानि पतिं। गन्धर्वयक्षपतगोरग्गसिद्धसाध्या विद्याधरामपवराप्सरसां गणाश्च येन्नि त्रिलोकनिलया सह भूतवर्गा प्राप्तिप्रदोषसमये हरपार्श्वसस्था। अतः प्रदोषे शिव एक एव पूज्योत्थनान्नि हरिपद्मजाद्या तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथा। एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः प्रतिग्रहेर्वयो निन्ये न दानाद्यैषु कर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहार्थां शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि पनिषद्धृतं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्ति नन्यमनसं गृहसरोजपूजां नित्यं प्रवृद्धि धनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाच्चितिरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ। देवा प्रदोषसमये भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणु दधत्पद्मजास्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाशमन्तास्थिता। सेवन्ति तमनप्रदोषसमये दिवं मृडानीपतिम्। गन्धर्वयक्षपतगोरग्गसिद्धसाध्या विद्याधरामपवराप्सरसां गणाश्च येन्नि त्रिलोकनिलया सह भूतवर्गा। प्राप्ति प्रदोषसमये हरपार्श्वसस्था। अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाद्या। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथा। एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः। प्रतिग्रहैरवयो निन्ये न दानाद्यैषु कर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्दोषपरिहार्थां शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि परिषद्धृतं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्ति नन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धि धनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाच्चितिरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवा प्रदोषसमये भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणु दधत्पद्मजास्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाशमन्तास्थिता। सेवन्ति तमनप्रदोषसमये दिवं मृडानीपतिम्। गन्धर्वयक्षपतगोरग्गसिद्धसाध्या विद्याधरामपवराप्सरसां गणाश्च येन्नि त्रिलोकनिलया सह भूतवर्गा। प्राप्ति प्रदोषसमये हरपार्श्वसस्था। अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाद्या। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथा। एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः। प्रतिग्रहैरवयो निन्ये न दानाद्यैषु कर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्दोषपरिहार्थां शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि परिषद्धृतं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य। कुर्वन्ति नन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रवृद्धि धनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाच्चितिरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवा प्रदोषसमये भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणु दधत् पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाशमन्तास्थिता सेवन्ति तमनप्रदोषसमये दिवं मृडानीपतिं गन्धर्वयक्षपतगोरग्गसिद्धसाध्या विद्याधरामपवराप्सरसां गणाश्च येन्नि त्रिलोकनिलया सह भूतवर्गा प्राप्ति प्रदोषसमये हरपार्श्वसस्था। अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाद्या तस्मिन् महेशे विधिनिज्यमाने सर्वे प्रसीदन्ति सुराधिनाथा। एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः प्रतिग्रहेरवयो निन्ये न दानाद्यैषु कर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहार्थां शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि पनिषद्धृतं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्ति नन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रवृद्धि धनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाच्चितिरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवा प्रदोषसमये भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणु दधत् पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाशमन्तास्थिता सेवन्ति तमनप्रदोषसमये दिवं मृडानीपतिं गन्धर्वयक्षपतगोरग्गसिद्धसाध्या विद्याधरामपवराप्सरसां गणाश्च येन्नि त्रिलोकनिलया सह भूतवर्गा प्राप्ति प्रदोषसमये हरपार्श्वसस्था। अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाद्या तस्मिन् महेशे विधिनिज्यमाने सर्वे प्रसीदन्ति सुराधिनाथा। एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः प्रतिग्रहेरवयो निन्ये न दानाद्यैषु कर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहार्थां शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि पनिषद्धृतं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः। सारोऽयमीश्वरपदाम्बुरुहस्य शिवा। येनार्चयन्ति गिरिजां समये प्रदोषे येनार्चितां शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्ति नन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धि धनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाच्चितिरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ। देवा प्रदोषसमयेऽनुभजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणु दधत्पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवासमन्तास्थिता। सेवन्ति तमनप्रदोषसमये दिवं मृडानीपतिं। गन्धर्वयक्षपतगोरग्गसिद्धसाध्या विद्याधरामपवराप्सरसां गणाश्च। येन्नि त्रिलोकनिलया सह भूतवर्गा प्राप्ति प्रदोषसमये हरपार्श्वसस्था। अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाद्या। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथा। एषति तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः। प्रतिग्रहेरवयो निन्ये न दानाद्येषु कर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्दोषपरिहार्थां सरळां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि परिषद्धृतं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य शिवा। येनार्चयन्ति गिरिजां समये प्रदोषे येनार्चितां शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्ति नन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धि धनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाच्चितिरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ। देवा प्रदोषसमयेऽनुभजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणु दधत्पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवासमन्तास्थिता। सेवन्ति तमनप्रदोषसमये दिवं मृडानीपतिं। गन्धर्वयक्षपतगोरग्गसिद्धसाध्या विद्याधरामपवराप्सरसां गणाश्च। येन्नि त्रिलोकनिलया सह भूतवर्गा प्राप्ति प्रदोषसमये हरपार्श्वसस्था। अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाद्या। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथा। एषति तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः। प्रतिग्रहैर्वयोनिन्ये न दानाद्यैषु कर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहार्थां शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि पनिषद्धृतं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य शिवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्ति नन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धि धनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाच्चितिरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ। देवा प्रदोषसमयेनु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणु दधत्पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवासमन्तास्थिता। सेवन्ति तमनप्रदोषसमये दिवं मृडानीपतिम्। गन्धर्वयक्षपतगोरग्गसिद्धसाध्या विद्याधरामपवराप्सरसां गणाश्च। येन्नि त्रिलोकनिलया सह भूतवर्गा प्राप्ति प्रदोषसमये हरपार्श्वसस्था। अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाद्या। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथा। एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः। प्रतिग्रहैर्वयोनिन्ये न दानाद्यैषु कर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहार्थां शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि पनिषद्धृतं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य शिवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्ति नन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धि धनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाच्चितिरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ। देवा प्रदोषसमयेनु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणु दधत्पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवासमन्तास्थिता। सेवन्ति तमनप्रदोषसमये दिवं मृडानीपतिम्। गन्धर्वयक्षपतगोरग्गसिद्धसाध्या विद्याधरामपवराप्सरसां गणाश्च। येन्नि त्रिलोकनिलया सह भूतवर्गा। प्राप्तिप्रदोषशमै हरपार्श्वसस्था। अतः प्रदोषे शिव एक एव पूज्योत्थनान्नि हरिपद्मजाद्या। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथा। एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः। प्रतिग्रहैर्वयो निन्ये न दानाद्यैषु कर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्दोषपरिहार्थां सरलां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि पनिषद्धृतं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्ति नन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धि धनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाच्चितिरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवा प्रदोषसमये भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणु दधत् पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाशमन्तास्थिता। सेवन्ति तमनप्रदोषसमये दिवं मृडानि पतिम्। गन्धर्वयक्षपतगोरग्गसिद्धसाध्या विद्याधरामपवराप्सरसां गणाश्च। येन्नि त्रिलोकनिलया सह भूतवर्गा प्राप्तिप्रदोषसमये हरपार्श्वसस्था। अतः प्रदोषे शिव एक एव पूज्योत्थनान्नि हरिपद्मजाद्या। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथा। एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः। प्रतिग्रहैर्वयो निन्ये न दानाद्यैषु कर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्दोषपरिहार्थां सरलां यातु शङ्करम्।